श्रीमद्देवी भागवतांतर्गतं मणिद्वीपवर्णनं 12వ स्कंदं अथ 10మోऽధ్యాయం 1వ శ్లోకం నుంచి 283వ శ్లోకం వరకు. వ్యాస ఉవాచ బ్రహ్మలోకాదూర్ధ్వభాగే సర్వలోకోऽస్తి యశ్రుతః మణిద్వీపः स एवास्ति यत्र देवी विराजते सर्वस्मादधिको यस्मात् सर्वलोकस्ततः स्मृतः पुरा पराम्बयैवायं कल्पितो मनसेच्छया सर्वादौ निजवासार्थं प्रकृत्या मूलभूतया कैलासादधिको लोको वैकुण्ठादपि चोत्तमः गोलोकादपि सर्वस्मात् सर्वलोकोऽधिकः स्मृतः नैतत्समं त्रिलोक्यां तु सुन्दरं विद्यते क्वचित् छत्रीभूतं त्रिजगतो भवसन्तापनाशकं छायाभूतं तदेवास्ति ब्रह्माण्डानां तु सत्तम बहुयोजनविस्तीर्णो गम्भीरस्तावदेव हि मणिद्वीपस्य परितो वर्तते तु सुधोदधिः मरुत्सङ्घट्टनोत्कीर्ण तरङ्गशतसङ्कुलः रत्नाच्छवालुकायुक्तो झषशङ्ख समाकुलः वीचिसङ्घर्षसञ्जात लहरीकणशीतलः नानाध्वजसमायुक्ता नानापोतगतागतैः विराजमानः परितस्त्रीररत्नद्रुमो महान् तदुत्तरमयो धातुर्निर्मितो गगने ततः सप्तयोजनविस्तीर्णः प्राकारो वर्तते महान् नानाशस्त्रप्रहरणा नानायुद्धविशारदाः रक्षकानिव सन्त्यत्र मोदमानाः समं ततः चतुर्द्वारसमायुक्तो द्वारपालशतान्वितः नानागणैः परिवृतो देवी भक्तियुतैर्नृप दर्शनार्थं समायान्ति ये देवा जगदीशितुः तेषां गणावसन्त्यत्र वाहनानि च तत्र हि विमानशतसङ्घर्ष घण्टास्वनसमाकुलः हयहेशाखुराघात बधिरीकृतदिङ्मुखः गणैः किल किलारावैर्वेतहस्त्रैश्च दाडिताः सेवका देवसङ्घानां भ्राजन्ते तत्र भूमिप तस्मिन् कोलाहले राजन्नशब्दकेनचित् क्वचित् कस्यचिच्छ्रूयतेऽत्यन्तं नानाध्वनिसमाकुले पदे पदे मिष्टवारि परिपूर्णसरांसि च वाटिका विविधा राजन् रत्नद्रुमविराजिताः तदुत्तरं महासारधातुनिर्मितमण्डलः सालोपरो महानस्ति गगनस्पर्शि यच्छिरः तेजसा स्याच्छतगुणः पूर्वशालादयं परः गोपुरद्वारसहितो बहुवृक्षसमन्वितः या वृक्षजातीयः सन्ति सर्वस्तास्तत्र सन्ति च निरन्तरं पुष्पयुता सदा फलसमन्विताः नवपल्लवसंयुक्ताः परसौरभसङ्कुलाः पनसावकुलालोध्राः कर्णिकाराश्च शिंशुपाः देवदारुकाञ्चनारा आम्राश्चैव सुमेरवः लिकुचाहिङ्गुलाश्चैला लवङ्गाः कक्
फलास्तथा पाटलामुचुकुन्दाश्च फलिन्यो जघने फलाः तालास्तमालाः सालाश्च कंकोला नागभद्रकाः पुन्नागाः पीलवः साल्वका वै कर्पूरशाखिनः अश्वकर्णा हस्तिकर्णा स्थालपर्णाश्च दाडिमाः गणिकाबन्धुजीवाश्च जम्बीराश्च कुरण्डकाः चाम्पेयाबन्धुजीवाश्च तथा वै कनकद्रुमाः कालागुरुद्रुमाश्चैव तथा चन्दनपादपाः खर्जूरायूथिकासालपर्ण्यश्चैव तथेक्षवः क्षीरवृक्षाश्च खधिराश्चिञ्चाभल्लातकास्तथा रुचकाः कुटजावृक्षा बिल्ववृक्षास्तथैव च तुलसीनां वनान्येवं मल्लिकानां तथैव च इत्यादितरुजातीनां वनान्युपवनानि च नानावापीशतैर्युक्तान्येवं सन्ति धराधिप कोकिलारावसंयुक्ता गुञ्जद्भ्रमरभूषिताः निर्यासस्राविणः सर्वे स्निग्धच्छायास्तरुत्तमाः नानाऋतुभवा वृक्षा नानापक्षिसमाकुलाः नानारसस्राविणीभिर्नदीभिरतिशोभिताः पारावतशुकव्रात सारिकापक्षमारुतैः हंसपक्षसमुद्भूत व्रातव्रातैश्चलद्रुमम् सुगन्धग्राहि पवनपूरितं तद्वनोत्तमं सहितं हरिणीयूथैर्धावमानैरितस्ततः नृत्यद्बर्हि कदम्बस्य केकारावै सुखप्रदैः नादितं तद्वनं दिव्यं मधुस्राविसमं ततः कांस्यसालादुत्तरे तु ताम्रसालः प्रकीर्तितः चतुरस्रसमाकार उन्नत्या सप्तयोजनः द्वयोस्तु सालयोर्मध्ये सम्प्रोक्ता कल्पवाटिकाः येषां तरूणां पुष्पाणि काञ्चनाभानि भूमिप पत्राणि काञ्चनाभानि रत्नबीजफलानि च दशयोजनगन्धो हि प्रसर्पति समं ततः तद्वनं रक्षितं राजन्वसन्तेन तु नानिशं पुष्पसिंहासनासीनः पुष्पछत्रविराजितः पुष्पभूषाभूषितश्च पुष्पासवविघूर्णितः मधुश्रीर्माधवश्रीश्च द्वे भार्ये तस्य सम्मते क्रीडतस्मेरवदने समस्तबककन्दुकैः अतीवरम्यं विपिनं मधुस्राविसमं ततः दशयोजनपर्यन्तं कुसुमामोदवायुना पूरितं दिव्यगन्धर्वैः साङ्गनैर्गानलोलुपैः शोभितं तद्वनं दिव्यं मत्तकोकिलनादितं वसन्तलक्ष्मीसंयुक्तं कामिकामप्रवर्धनं ताम्रसालादुत्तरत्र सीससालः प्रकीर्तितः समुच्चाय स्मृतोऽप्यस्य सप्तयोजनसङ्ख्यया सन्तानवाटिका मध्ये सालयोस्तु द्वयोर्नृप दशयोजनगन्धस्तु प्रसूनानां समं ततः हिरण्याभानि कुसुमान्युत्फुल्लानि निरन्तरम् अमृतद्रवसंयुक्त
फलानि मधुराणि च। ग्रीष्मर्तुर्नायकस्तस्या वाटिकाया नृपोत्तम। शुक्रश्रीश्च शुचिश्रीश्च द्वे भार्ये तस्य सम्मते। सन्तापत्रस्तलोकास्तु वृक्षमूलेषु संस्थिताः। नानासिद्धैः परिवृतो नानादेवैः समन्वितः। विलासिनीनां वृन्दैस्तु चन्दनद्रवपङ्किलैः पुष्पमालाभूषितैस्तु तालवृन्तकराम्बुजैः। प्राकारशोभितो राजन् शीतलाम्बुनिषेविभिः सीससालादुत्तरत्राप्यारकूटमयः शुभः। प्राकारो वर्तते राजन्मुनियोजनदैर्घ्यवान् हरिचन्दनवृक्षाणां वाटी मध्ये तयोः स्मृता। सालयोरधिनाथस्तु वर्षतुर्मेघवाहनः विद्युत्पिङ्गळनेत्रश्च जीमूतकवचस्मृतः। वज्रनिर्घोषमुखरश्चेन्द्रधन्वा समन्ततः सहस्रशो वारिधारा मुञ्चन्नास्ते गणावृतः। नभश्रीश्च नभस्य श्रीः स्वरस्यारस्य मालिनी अम्बादुलानिरत्निश्चाभ्रमन्ती मेघयन्तिका वर्षयन्ती चिपुणिका वारिधारा च सम्मताः। वर्षतोर्द्वादश प्रोक्ताः शक्तयो मदविह्वलाः नवपल्लववृक्षाश्च नवीनलतिकान्विताः हरितानि तृणान्येव वेष्टितायैर्धराखिला। नदीनदप्रवाहाश्च प्रवहन्ति च वेगतः सरांसि कलुषाम्बूनि रागिचित्तसमानि च। वसन्ति देवासिद्धाश्च ये देवी कर्मकारिणः वापीकूपतटाकाश्च यैर्देव्यर्थं समर्पिताः। ते गणानि वसन्त्यत्र सविलासाश्च साङ्गनाः। आरकूटमयादग्रे सप्तयोजनदैर्घ्यवान् पञ्चलोहात्मकः सालो मध्ये मन्दारवाटिका नानापुष्पलताकीर्णा नानापल्लवशोभिता। अधिष्ठातात्र सम्प्रोक्तः शरदृतुरनामयः इषुलक्ष्मीरूर्जलक्ष्मीर्द्वे भार्ये तस्य सम्मते। नानासिद्धा वसन्त्यत्र साङ्गनाः सपरिच्छदाः पञ्चलोहमयादग्रे सप्तयोजनदैर्घ्यवान् दीप्यमानो महाशृङ्गैर्वर्तते रौप्यसालकः पारिजाताटवी मध्ये प्रसूनस्तबकान्विता। दशयोजनगन्धीनि कुसुमानि समं ततः मोदयन्ति गणान् सर्वाण्ये देवी कर्मकारिणः। तत्राधिनाथ सम्प्रोक्तो हेमन्तर्तुर्महोज्ज्वलः सगणस्नायुधः सर्वान् रागिणो रञ्जयन् नृप। सहस्रीश्च सहस्यश्रीर्द्वे भार्ये तस्य सम्मते। वसन्ति तत्र सिद्धाश्च ये देवी व्रतकारिणः। रौप्यसालमयादग्रे सप्तयोजनदैर्घ्यवान् सौवर्णसालसम्प्रोक्त स्तप्तहाटककल्पितः
मध्ये कदम्बवाटीतु पुष्पपल्लवशोभिता कदम्बमदिराधाराः प्रवर्तन्ते सहस्रशः याभिर्निपीतपीताभिर्निजानन्दोऽनुभूयते तत्राधिनाथ सम्प्रोक्त शैशिरतुर्महोदयः तपश्रीश्च तपस्य श्रीर्द्वे भार्ये तस्य सम्मते मोदमानः सहैताभ्यां वर्तते शिशिराकृतिः नानाविलाससंयुक्तो नानागणसमावृतः निवसन्ति महासिद्धा ये देवी दानकारिणः नानाभोगसमुत्पन्न महानन्दसमन्विताः साङ्गनाः परिवार्यैस्तु सङ्घषः परिवारिताः स्वर्णसालमयादग्रे मुनियोजनदैर्घ्यवान् पुष्परागमयः सालः कुङ्कुमारुणविग्रहः पुष्परागमयी भूमिर्वनान्युपवनानि च रत्नवृक्षालवालाश्च पुष्परागमया स्मृताः प्राकारो यस्य रत्नस्य तद्रत्नरचिताद्रुमाः वनभूः पक्षिणश्चैव रत्नवर्णजलानि च मण्डपामण्डपस्तम्भाः सरांसि कमलानि च प्राकारे तत्र यद्यत् स्यात् तत्सर्वं तत्समं भवेत् परिभाषेयमुद्दिष्टा रत्नसालादिषु प्रभो तेजसा स्यालक्षगुणः पूर्वसालात् परो नृप दिक्पालानि वसन्त्यत्र प्रतिब्रह्माण्डवर्तिनां दिक्पालानां समष्ट्यात्मरूपाः स्फूर्जद्वरायुधाः पूर्वाशायां समुत्तुङ्ग शृङ्गापूरमरावती नानोपवनसंयुक्ता महेन्द्रस्तत्र राजते स्वर्गशोभा च या स्वर्गे यावती स्यात्ततोऽधिका समष्टिशतनेत्रस्य सहस्रगुणतः स्मृता ऐरावतसमारूढो वज्रहस्तः प्रतापवान् देवसेनापरिवृतो राजतेऽत्र शतक्रतुः देवाङ्गनागणयुता शची तत्र विराजते वह्निकोणे वह्निपुरी वह्निपूः सदृशी नृपा स्वाहा स्वधा समायुक्तो वह्निस्तत्र विराजते निजवाहनभूषाढ्यो निजदेवगणैर्वृतः यां याशायां यमपुरी तत्र दण्डधरो महान् स्वभटैर्वेष्टितो राजन् चित्रगुप्तपुरोगमैः निजशक्तियुतो भास्वत्तनयोस्तियमो महान् नैऋत्यां दिशि राक्षस्यां राक्षसैः परिवारितः खड्गधारी स्फुरन्नास्ते निर्वृतिर्निजशक्तियुक् वारुण्यां वरुणो राजा पाशधारी प्रतापवान् महाझषसमारूढो वारुणीमधुविह्वलः निजशक्तिसमायुक्तो निजयादो गणान्वितः समास्ते वारुणे लोके वरुणानीरताकुलः वायुकोणे वायुलोको वायुस्तत्राधितिष्ठति वायुसाधनसंसिद्ध
योगिभिः परिवारितः ध्वजहस्तो विशालाक्षो मृगवाहनसंस्थितः मरुद्गणैः परिवृतो निजशक्तिसमन्वितः उत्तरस्यां दिशि महान्यक्षलोकोऽस्ति भूमिप यक्षाधिराजस्तत्रास्ते वृद्धिरुद्यादिशक्तिभिः नवभिर्निधिभिर्युक्ता स्तुन्दिलोधननायकः मणिभद्रः पूर्णभद्रो मणिमान् मणिकन्धरः मणिभूषो मणिस्रग्वी मणिकार्मुकधारकः इत्यादि यक्षसेनानी सहितो निजशक्तियुक् ईशानकोणे सम्प्रोक्तो रुद्रलोको महत्तरः अनर्घ्यरत्नखचितो यत्र रुद्रोऽधिदैवतं मन्युमान्दीप्तनयनो बद्धपृष्ठमहेषुधिः स्फूर्जधनुर्वामहस्तोद्धिज्य धन्वभिरावृतः स्वसमानैरसङ्ख्यातरुद्रैः शूलवरायुधैः विकृतास्यैः कराळास्यैर्वमध्वह्निभिरावृतः दशहस्तैः शतकरैः सहस्रभुजसंयुतैः दशपादैर्दशग्रीवैस्त्रिनेत्रैरुग्रमूर्तिभिः अन्तरिक्षचरा ये च भूमिचरा स्मृताः रुद्राध्याये स्मृता रुद्रा सैः सर्वैश्च समावृतः रुद्राणीकोटिसहितो भद्रकाल्यादिमातृभिः नानाशक्तिसमाविष्टडामर्यादिगणावृतः वीरभद्रादिसहितो रुद्रो राजन् विराजते मुण्डमालाधरो नागवलयो नागकन्धरः व्याघ्रचर्मपरिधानो गजचर्मोत्तरीयकः चिताभस्माङ्गलिप्ताङ्गः प्रमथादिगणावृतः निनदड्डमरुद्वानैर्भदिरीकृतदिग्मुखः अट्टहासास्फोटशब्दैः सन्त्रासितनभस्थलः भूतसङ्घसमाविष्टो भूतावासो महेश्वरः ईशानदिक्पतिः सोऽयं नाम्ना चेशान एव च व्यास उवाच पद्मरागमयादग्रे कुङ्कुमारुणविग्रहः पद्मरागमयः सालो मध्ये भूश्चैव तादृशी दशयोजनवान् दैर्घ्ये गोपुरद्वारसंयुतः तन्मणिस्तम्भसंयुक्ता मण्डपाः शतशो मध्ये भुवि समासीना चतुष्षष्टिमिताः कलाः नानायुधधरा वीरा रत्नभूषणभूषिताः प्रत्येकलोकस्तासां तु तत्तल्लोकस्य नायकाः समन्तात् पद्मरागस्य परिवार्यस्थिताः सदा स्वस्वलोकजनैर्जुष्टा स्वस्ववाहनहेतिभिः तासां नामानि वक्ष्यामि शृणु त्वं जनमेजय पिङ्गळाक्षी विशालाक्षी समृद्धिर्वृद्धिरेव च श्रद्धा स्वाहा स्वधाभिख्या माया संज्ञावसुन्धरा त्रिलोकधात्री सावित्री गायत्री त्रिदशेश्वरी सुरूपा बहुरूपा च स्कन्दमाताच्युतप्रिया
विमला चामला तद्वदरुणी पुनरारुणी प्रकृतिर्विकृतिः सृष्टिः स्थितिः संहृतिरेव च सन्ध्या माता सती हंसी मद्दिका वज्रिका परा देवमाता भगवती देवकी कमलासना त्रिमुखी सप्तमुख्यन्या सुरासुरविमर्दिनी लम्बोष्ठी चोध्वकेशी च बहुशीर्षा वृकोदरी रथरेखा वया पश्चाश्च शिरेखा तथा परा गगनवेगा पवनवेगा चैव ततः परम् अग्रे भुवनपाला सा तत्पाश्चान्मदनातुरा अनङ्गानङ्गमथना तथैवानङ्गमेखला अनङ्गकुसुमा पश्चाद्विश्वरूपासुराधिका क्षयङ्करी भवेच्छक्ति रक्षोभ्या च ततः परं सत्यवादिन्यतः प्रोक्ता बहुरूपा शुचिव्रता उदाराख्या च वागीशी चतुष्षष्टिः मिताः स्मृता ज्वलजिह्वाननाः सर्वा वमन्त्यो वह्निमुल्बणम् जलं पिबामः सकलं संहरामो विभावसं पवनं स्तम्भयामोऽद्य भक्षयामोऽखिलं जगत् इति वाचं सङ्गिरं ते क्रोधसंरक्तलोचनाः चापबाणधराः सर्वा युद्धायैवोत्सुकाः सदा दंष्ट्राकटकटारावैर्बधिरीकृत दिङ्मुखाः पिङ्गोर्ध्वकेश्य सम्प्रोक्ताश्चापबाणधराः सदा शताक्षौहिणिकासेना प्येकैकस्याः प्रकीर्तिता एकैकशक्तेः सामर्थ्यं लक्षब्रह्माण्डनाशने शताक्षौहिणिकासेना तादृशी नृपसत्तम किं न कुर्याज्जगत्यस्मिन्नः सङ्ख्यं वक्तुमेव तत् सर्वापि युद्धसामग्री तस्मिन् साले स्थिता मुने रथानां गणना नास्ति हयानां करिणां तथा शस्त्राणां गणना तद्वद्गणानां गणना तथा पद्मरागमयादग्रे गोमेदमणिनिर्मितः दशयोजनदैर्घ्येण प्राकारो वर्तते महान् भास्वज्जपाप्रसूनाभो मध्यभूस्तस्य तादृशी गोमेदकल्पितान्येव तद्वासि सदनानि च पक्षिणस्तम्भवर्याश्च वृक्षावाप्यः सरांसि च गोमेदकल्पिता एव कुङ्कुमारुणविग्रहाः तन्मध्यस्था महादेव्यो द्वात्रिंशच्चक्तयः स्मृताः नानाशस्त्रप्रहरणा गोमेदमणिभूषिताः प्रत्येकलोकवासिन्यः परिवार्य समन्ततः गोमेदसाले सन्नद्धाः पिशाचवदनान् नृप स्वर्लोकवासिभिर्नित्यं पूजिताश्चक्रबाहवः क्रोधरक्ते क्षणाभिन्धि पचच्छिन्दिदहेति च वदन्ति सततं वाचं युद्धोत्सुकहृदन्तराः एकैकस्या महाशक्तेर्दशाक्षौहिणिकामता सेना तत्राप्येकशक्तिर्लक्षब्रह्माण्डनाशिनी
तादृशीनां महासेना वर्णनीया कथं नृप। रथानां नैव गणना वाहनानां तथैव च सर्वयुद्धसमारम्भस्तत्र देव्या विराजते। तासां नामानि वक्ष्यामि पापनाशकराणि च। विद्या ह्रीपुष्टयः प्रज्ञा सिनीवालीकुहुस्तथा रुद्रा वीर्या प्रभानन्दा पोषिणीरुद्दिदा शुभा। कालरात्रिर्महारात्रिर्भद्रकाळीकपर्दिनी विकृतिर्दण्डिमुण्डिन्यौ सेन्दुखण्डाशिखण्डिनी निशुम्भशुम्भमथिनी महिषासुरमर्दिनी। इन्द्राणी चैव रुद्राणी शङ्करार्धशरीरिणी नारी नारायणी चैव त्रिशूलिन्यपि पालिनी। अम्बिकाह्लादिनी पश्चादित्येवं शक्तयः स्मृताः यध्येताः कुपिता देव्यस्तदा ब्रह्माण्डनाशनं पराजयो न चैतासां कदाचित् क्वचिदस्ति हि। गोमेदकमयादग्रे सद्वज्रमणिनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारसंयुतः कपाटशृङ्खलाबद्धो नववृक्षसमुज्ज्वलः सालस्तन्मध्यभूम्यापि सर्वं हीरमयं स्मृतं। गृहाणि वीथयोरथ्या महामार्गाङ्गणानि च वृक्षालवालतरवः सारङ्गा अपि तादृशाः। दीर्घिकाश्रेणयो वाप्यस्तटाकाः कूपसंयुताः तत्र श्रीभुवनेश्वर्या वसन्ति परिचारिकाः एकैकलक्षदासीभिः सेविता मदगर्विताः। तालवृन्तधरा काश्चिच्चषकाद्यकराम्बुजाः काश्चित्ताम्बूलपात्राणि धारयन्त्योतिगर्विताः काश्चित्तुच्छत्रधारिण्यश्चामराणां विधारिकाः नानावस्त्रधराः काश्चित् पुष्पकराम्बुजाः नानादर्शकराः काश्चित् कुङ्कुमलेपनम् धारयन्त्यः कज्जलं च सिन्दूरचषकं पराः काश्चिच्चित्रकनिर्मात्र्यः पादसंवाहने रताः काश्चित्तु भूषाकारिण्यो नानाभूषाधराः पराः पुष्पभूषणनिर्मात्र्यः पुष्पशृङ्गारकारिकाः नानाविलासचतुराः बह्व्य एवं विधाः पराः निबद्धपरिधानीया युवत्यः सकला अपि देवी कृपालेशवशा तुच्छीकृतजगत्त्रयाः एतादूत्य स्मृता देव्यः शृङ्गारमदगर्विताः तासां नामानि वक्ष्यामि शृणु मे नृपसत्तम अनङ्गरूपा प्रथमा व्यनङ्गमदना परा तृतीया तु ततः प्रोक्ता सुन्दरी मदनातुरा ततो भुवनवेगा स्यात् तथा भुवनपालिका स्यात् सर्वशिशिरानङ्ग वदनानङ्गमेखला विद्युद्धामसमानाङ्ग्यः क्वणत्काञ्चीगुणान्विताः रणन्मञ्जीरचरणा बहिरन्तरितस्ततः
धावमानास्तु शोभन्ते सर्वा विद्युल्लतोपमाः कुशलाः सर्वकार्येषु वेत्रहस्ताः समन्ततः अष्टदिक्षुत्तथैतासां प्राकाराद् बहिरेव च सदनानि विराजन्ते नानावाहनहेतिभिः वज्रसालादग्रभागे सालो वैडूर्यनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारभूषितः वैडूर्यभूमि सर्वापि गृहाणि विविधानि च वीथ्योरथ्या महामार्गा सर्वे वैडूर्यनिर्मिताः वापीकूपतटाकाश्च स्रवन्तीनां तटानि च वालुका चैव सर्वापि वैडूर्यमणिनिर्मिता तत्राष्टदिक्षु परितो ब्राह्मादीनां च मण्डलं निजैर्गणैः परिवृतं भ्राजते नृपसत्तम प्रतिब्रह्माण्डमातॄणां ताः समष्टय ईरिताः ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणी चामुण्डाः सप्तमातरः अष्टमी तु महालक्ष्मीर्नाम्ना प्रोक्तास्तु मातरः ब्रह्मरुद्रादिदेवानां समाकारास्तु ताः स्मृताः जगत्कल्याणकारिण्य स्वस्वसेना समावृताः तत्सालस्य चतुर्द्वार्षु वाहनानि महेशितुः सज्जानि नृपते सन्ति सालङ्काराणि नित्यशः दन्तिनः कोटिशो वाहाः कोटिशशिबिकास्तथा हंसा सिंहाश्च गरुडा मयूरा वृषभास्तथा तैर्युक्ताः सन्ध्यनास्तद्वत्कोटिशो नृपनन्दन पार्ष्णिग्राहसमायुक्ता ध्वजैराकाशचुम्बिनः कोटिशस्तु विमानानि नानाचिह्नान्वितानि च नानावादित्रयुक्तानि महाध्वजयुतानि च वैडूर्यमणिसालस्याप्यग्रे सालः परस्मृतः दशयोजनतुङ्गोऽसा विन्द्रनीलाश्मनिर्मितः तन्मध्यभूस्तथा वीथ्यो महामार्गा गृहाणि च वापीकूपतटाकाश्च सर्वे तन्मणिनिर्मिताः तत्र पद्मं तु सम्प्रोक्तं बहुयोजनविस्तृतं षोडशारं दीप्यमानं सुदर्शनमिवापरं तत्र षोडशशक्तीनां स्थानानि विविधानि च सर्वोपस्करयुक्तानि समृद्धानि वसन्ति तासां नामानि वक्ष्यामि शृणु मे नृपसत्तम कराळी विकाराळी च तथोमा च सरस्वती श्रीदुर्गोषा तथा लक्ष्मी श्रुतिश्चैव स्मृतिर्धृतिः श्रद्धा मेधामतिः कान्तिरार्या षोडशशक्तयः नीलजीमूतसङ्काशाः करवालकराम्बुजाः समाः खेटकधारिण्यो युद्धोपक्रान्तमानसाः सेनान्यः सकला एताः श्रीदेव्या जगदीशितुः प्रतिब्रह्माण्डसंस्थानां शक्तीनां नायिका स्मृताः ब्रह्माण्डक्षोभकारिण्यो देवी सत्युपबृंहिताः नानारथसमारूढा नानाशक्तिभिरन्विताः एतत्पराक्रमं वक्तुं सहस्रास्योऽपि न क्षमः
इन्द्रनीलमहासालादग्रे तु बहुविस्तृतः मुक्ताप्राकारमुदितो दशयोजनदैर्घ्यवान् मध्यभूः पूर्ववत्रोक्ता तन्मध्ये अष्टदलाम्बुजं मुक्तामणिगुणाकीर्णं विस्तृतं तु सकेसरं तत्र देवी समाकारा देव्यायुधधरा सदा सम्प्रोक्ता अष्टमन्त्रिण्यो जगद्वार्ता प्रबोधिकाः देवी समानभोगास्ता इङ्गितज्ञास्तु पण्डिताः कुशलाः सर्वकार्येषु स्वामिकार्यपरायणाः देव्यभिप्रायबोध्यस्ताश्चतुरा अतिसुन्दराः नानाशक्तिसमायुक्ताः प्रतिब्रह्माण्डवर्तिनां प्राणिनां ताः समाचारं ज्ञानशक्त्या विदन्ति च तासां नामानि वक्ष्यामि मत्तः शृणु नृपोत्तम अनङ्गकुसुमा प्रोक्ताप्यनङ्गकुसुमातुरा अनङ्गमदना तद्वदनङ्गमदनातुरा भुवनपाला गगनवेगा चैव ततः परं शशिरेखा च गगनरेखा चैव ततः परं पाशाङ्कुशवराभीतिधराः अरुणविग्रहाः विश्वसम्बन्धिनीं वार्तां बोधयन्ति प्रतिक्षणं मुक्तासालादग्रभागे महामारकतोपरः सालोत्तमः समुद्दिष्टो दशयोजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि तथैव च षट्कोणमत्र विस्तीर्णं कोणस्तादेवता शृणु पूर्वकोणे चतुर्वक्त्रो गायत्री सहितो विधिः कुण्डिकाक्षगुणाभीति दण्डायुधधरः परः तदायुधधरा देवी गायत्री परदेवता वेदाः सर्वे मूर्तिमन्तशास्त्राणि विविधानि च स्मृतयश्च पुराणानि मूर्तिमन्ति वसन्तिः ये ब्रह्मविग्रहाः सन्ति गायत्री विग्रहाश्च ये व्याहृतीनां विग्रहाश्च ते नित्यं तत्र सन्तिः रक्षः कोणे शङ्खचक्रगदाम्बुजकराम्बुजा सावित्री वर्तते तत्र महाविष्णुश्च तादृशः ये विष्णुविग्रहाः सन्ति मत्स्यकूर्मादयोऽखिलाः सावित्रिविग्रहा ये च ते सर्वे तत्र सन्तिः वायुकोणे परस्वक्षमालाभयवरान्वितः महारुद्रो वर्ततेऽत्र सरस्वत्यपि तादृशी ये ये तु रुद्रभेदाः स्युर्दक्षिणाः स्यादयो नृप गौरीभेदाश्च ये सर्वे ते तत्र निवसन्तिः चतुष्षष्ट्यागमा ये च ये चान्येऽप्यागमा स्मृताः ते सर्वे मूर्तिमन्तश्च तत्र वै निवसन्तिः अग्निकोणे रत्नकुम्भं तथा मणिकरण्डकं दधानो निजहस्ताभ्यां कुबेरो धनदायकः नानावीथिसमायुक्तो महालक्ष्मीसमन्वितः देव्या निधिपतिस्त्वास्ते स्वगणैः परिवेष्टितः
वारुणे तु महाकोणे मदनो रतिसंयुतः पाशाङ्कुशधनुर्बाणधरो नित्यं विराजते शृङ्गारामूर्तिमन्तस्तु तत्र सन्निहिताः सदा ईशानकोणे विघ्नेशो नित्यं तुष्टिसमन्वितः पाशाङ्कुशधरो वीरो विघ्नहर्ता विराजते विभूतयो गणेशस्य यायाः सन्ति नृपोत्तम ताः सर्वाणि वसन्त्यत्र महेश्वर्यसमन्विताः प्रतिब्रह्माण्डसंस्थानां ब्रह्मादीनां समष्टयः एते ब्रह्मादयः प्रोक्ताः सेवन्ते जगदीश्वरीम् महामारकतस्याग्रे शतयोजनदैर्घ्यवान् प्रवालसालोऽस्त्यपरः कुङ्कुमारुणविग्रहः मध्यभूस्तादृशी प्रोक्ता सदनानि च पूर्ववत् तन्मध्ये पञ्चभूतानां स्वामिन्यः पञ्च सन्ति च हृल्लेखा गगनारक्ता चतुर्थी तु कराळिका महोच्छुष्मा पञ्चमी च पञ्चभूतसमप्रभाः पाशाङ्कुशवराभीतिधारिण्यो अमितभूषणाः देवी समानवेषाढ्या नवयौवनगर्विताः प्रवालसालादग्रे तु नवरत्नविनिर्मितः बहुयोजनविस्तीर्णो महासालोऽस्ति भूमिप तत्र चाम्नाय देवीनां सदनानि बहून्यपि नवरत्नमयान्येव तटाकाश्च सरांसि च श्रीदेव्या एव तारास्युस्ते तत्र निवसन्ति महाविद्या महाभेदाः सन्ति तत्रैव भूमिप निजावरणदेवीभिर्निजभूषणवाहनैः सर्वा देव्यो विराजन्ते कोटिसूर्यसमप्रभाः सप्तकोटिमहामन्त्रदेवताः सन्ति तत्र हि नवरत्नमयादग्रे चिन्तामणिगृहं महत् तत्रत्यं वस्तुमात्रं तु चिन्तामणिविनिर्मितं सूर्योद्गारोपलैस्तद्वश्चन्द्रोद्गारोपलैस्तथा विद्युत्प्रभोपलैः स्तम्भाः कल्पितास्तु सहस्रशः येषां प्रभाभिरन्तस्थं वस्तु किञ्चिन्न दृश्यते व्यास उवाच तदेव देवी सदनं मध्यभागे विराजते सहस्रस्तम्भसंयुक्ताश्चत्वारस्तेषु मण्डपाः शृङ्गारमण्डपश्चैको मुक्तिमण्डप एव च ज्ञानमण्डपसंज्ञस्तु तृतीयः परिकीर्तितः एकान्तमण्डपश्चैव चतुर्थः परिकीर्तितः नानावितानसंयुक्ता नानाधूपैस्तु धूपिताः कोटिसूर्यसमाः कान्त्या भ्राजन्ते मण्डपाः शुभाः तन्मण्डपानां परितः काश्मीरवनिका स्मृता मल्लिका कुन्दवनिका यत्र पुष्कलताः स्थिताः असङ्ख्याता मृगमदैः पूरितास्तत्स्रवानृपा महापद्माटवी तद्वद्रत्नसोपाननिर्मिता सुधारसेन सम्पूर्णा गुञ्जन्मत्तमधुव्रता हंसकारण्डवाकीर्णा गन्धपूरितदिक्तटा
वनिकानां सुगन्धैस्तु मणिद्वीपं सुवासितं शृङ्गारमण्डपे देव्यो गायन्ति विविधैः स्वरैः सभासदो देववरा मध्ये श्रीजगदम्बिका मुक्तिमण्डपमध्ये तु मोचयत्यनिशं शिवा ज्ञानोपदेशं कुरुते तृतीये नृपमण्डपे चतुर्थमण्डपे चैव जगद्रक्षाविचिन्तनं मन्त्रिणी सहिता नित्यं करोति जगदम्बिका चिन्तामणिगृहे राजन् शक्तितत्त्वात्मकैः परैः सोपानैर्दशभिर्युक्तो मञ्चकोऽप्यधिराजते ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते पञ्चखुराः प्रोक्ताः फलकस्तु सदाशिवः तस्योपरि महादेवो भुवनेशो विराजते या देवी निजलीलाद्धं द्विधा भूता बभूवः सृष्ट्यादौ तु स एवायं तदर्धाङ्गो महेश्वरः कन्दर्पदर्पनाशोऽध्यत्कोटिकन्दर्पसुन्दरः पञ्चवक्त्रस्त्रिनेत्रश्च मणिभूषणभूषितः हरिणाभीतिपरशून्वरं च निजबाहुभिः दधानः षोडशाब्दोऽसौ देवसर्वेश्वरो महान् कोटिसूर्यप्रतीकाशश्चन्द्रकोटिसुशीतलः शुद्धस्फटिकसङ्काशस्त्रिनेत्रशीतलद्युतिः वामाङ्के सन्निषन्नास्य देवी श्रीभुवनेश्वरी नवरत्नगणाकीर्णकाञ्चीदामविराजिता सप्तकाञ्चनसन्नद्धवैडूर्यां गदभूषणा कनश्रीचक्रताटङ्कविटङ्कवदनाम्बुजा ललाटकान्तिविभवविजितार्धसुधाकरा बिम्बकान्तितिरस्कारिरदच्छदविराजिता लसत्कुङ्कुमकस्तूरीतिलकोद्भासितानना दिव्यचूडामणिस्फारचञ्चच्छन्द्रकसूर्यका उद्यत्कविसमस्वच्छनासाभरणभासुरा चिन्ताकलम्बितस्वच्छमुक्ता गुच्छविराजिता पटीरपङ्ककर्पूरकुङ्कुमालं कृतस्थने विचित्रविविधाकल्पा कम्बुसङ्काशकन्धरा दाडिमीफलबीजाभदन्तपङ्क्तिविराजिता अनर्घ्यरत्नघटितमुकुटाञ्चितमस्तका मत्तालिमालविलसदलकाढ्यमुकाम्भुजा कलङ्ककार्स्य निर्मुक्ता शरच्चन्द्रनिभानना जाह्नवीसलिलावर्तशोभिनाभिविभूषिता माणिक्यशकलाबद्धमुद्रिकाङ्गुलिभूषिता पुण्डरीकदलाकारनयनत्रयसुन्दरी कल्पिताच्च महारागपद्मरागोज्ज्वलप्रभा रत्नकिङ्किणिकायुक्तरत्नकङ्कणशोभिता मणिमुक्तासरापार लसत्पदकसन्ततिः रत्नाङ्गुलिप्रविततप्रभाजाललसत्करा कंचुकी गुम्फितापार नानारत्नततिद्युतिः मल्लिकामोदिधम्मिल्ल मल्लिकालिसरावृता सुवृत्तनिबिडोत्तुङ्गकुचभारालसा शिवा वरपाशाङ्कुशाभीतिलसद्बाहुचतुष्टया सर्वशृङ्गारवेषाढ्या सुकुमाराङ्गवल्लरी सौन्दर्यधारा सर्वस्वा निर्व्याजकरुणामयी निजसल्लापमाधुर्यविनिर्भर्सितकच्छपि कोटिकोटिरवीन्दूनां कान्तिं याभिप्रतीपरा नानासखीर्भिरासीभिस्तथा देवाङ्गनादिभिः सर्वाभिर्देवताभिस्तु समं तात्परिवेष्टिता इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या समन्विता लज्जातुष्टिस्तथा पुष्टिः कीर्तिः कान्तिः क्षमादया
बुद्धिर्मेधा स्मृतिर्लक्ष्मीः मूर्तिमत्योऽङ्गना स्मृताः जया च विजया चैवाप्यजिता चापराजिता नित्या विलासिनी दोग्ध्री त्वघोरा मङ्गला नवा पीठशक्तय एतास्तु सेवन्ते यां पराम्बिकां यस्यास्तु पार्श्वभागे स्तो निधीतौ शङ्खपद्मकौ नवरत्नवहानद्यस्तथा वैकाञ्चनश्रवाः सप्तधातुवहानद्यो निधिभ्यां तु विनिर्गताः सुधासिन्ध्वन्तगामिन्यस्ताः सर्वान् नृपसत्तम सा देवी भुवनेशानि तद्वामाङ्के विराजते सर्वेषत्वं महेशस्य यत्सङ्गादेव नान्यथा चिन्तामणिगृहस्यास्य प्रमाणं शृणु भूमिप सहस्रयोजनायामं महान्तस्तत्प्रचक्षते तदुत्तरे महाशालाः पूर्वस्माद्विगुणाः स्मृताः अन्तरिक्षगतं त्वेतन्निराधारं विराजते सङ्कोचश्च विकासश्च जायतेऽस्य निरन्तरं पटवत्कार्यवशतः प्रलये सर्जने तथा शालानां चैव सर्वेषां सर्वकान्तिपरावधि चिन्तामणिगृहं प्रोक्तं यत्र देवी महोमयी ये ये उपासकाः सन्ति प्रतिब्रह्माण्डवर्तिनः देवेषु नागलोकेषु मनुष्येष्वितरेषु च श्रीदेव्यास्ते च सर्वेऽपि व्रजन्त्यत्रैव भूमिप देवी क्षेत्रे ये त्यजन्ति प्राणान् देव्यर्चने रताः ते सर्वे यान्ति तत्रैव यत्र देवी महोत्सवा घृतकुल्या दुग्धकुल्या दधिकुल्या मधुस्रवाः स्यन्दन्ति सरितः सर्वास्तथामृतवहाः पराः द्राक्षारसवहाः काश्चिज्जम्बूरसवहाः पराः आम्रेक्षुरसवाहिन्यो नद्यस्तास्तु सहस्रशः मनोरथफला वृक्षा व्याप्यः कूपास्तथैव च यथेष्टपानफलदा न न्यूनं किञ्चिदस्ति न रोगफलितं वापि जरा वापि कदाचन न चिन्ता न च मात्सर्यं कामक्रोधादिकं तथा सर्वे युवानसस्त्रीका सहस्रादित्यवर्चसः भजन्ति सततं देवीं तत्र श्रीभुवनेश्वरीं केचित् सलोकतापन्नाः केचित् सामीप्यतां गताः सरूपतां गताः केचित् साष्ठितां च परे गताः यास्तु देवतास्तत्र प्रतिब्रह्माण्डवर्तिनां समष्टयः स्थितास्तास्तु सेवन्ते जगदीश्वरीं सप्तकोटिमहामन्त्रा मूर्तिमन्त उपासते महाविद्याश्च सकला स्वाम्यावस्थात्मिकां शिवां कारणब्रह्मरूपां तां मायाशबलविग्रहाम् इत्थं राजन्मया प्रोक्तं मणिद्वीपं महत्तरं न सूर्यचन्द्रौ नो विद्युत्कोटयोऽग्निस्तथैव च एकस्य भासा कोट्यं स कोट्यं शेनापि ते समाः क्वचिद्विद्रुमसङ्कासं क्वचिन्मरकतच्छवी विद्युद्भानुसमच्छायं मध्यसूर्यसमं क्वचित् विद्युत्कोटिमहाधारा सारकान्तिततं क्वचित् सिन्दूरनीलेन्द्र माणिक्यसदृशच्छवी हीरहारमहागर्भा दघद्धगितदिक्तटं कान्त्यादावानलसमं तप्तकाञ्चनसन्निभं क्वचिच्चन्द्रोपलोद्गारं सूर्योद्गारं च कुत्रचित्
रत्नशृङ्गिसमायुक्तं रत्नप्राकारगोपुरं रत्नपत्रैरत्नफलैर्वृक्षैश्च परिमण्डितं नृत्यन्मयूरसङ्घैश्च कपोतरणितोज्ज्वलं कोकिलाकाकलीलापैः शुकलापैश्च शोभितं सुरम्यरमणीयाम्बुलक्षावधिसरोवृतं तन्मध्यभागविलसद्विकचद्रत्नपङ्कजैः सुगन्धिभिः समं तात्तु वासितं शतयोजनं मन्दमारुतसम्भिन्नचलद्रुमसमाकुलं चिन्तामणिसमूहानां ज्योतिषावितताम्बरं रत्नप्रभाभिरभितो धगद्धगितदिक्तटं वृक्षव्रातमहागन्धव्वातव्रातसुपूरितं धूपधूपायितं राजन्मणिद्वीपायुतोज्ज्वलं मणिजालकसच्चित्रतरलोदरकान्तिभिः दिङ्मोहजनकं चेतत् दर्पणोदरसंयुतम्। फलश्रुति ऐश्वरस्य समग्रस्य शृङ्गारस्याखिलस्य च सर्वज्ञतायाः सर्वायास्तेजपश्चाखिलन्यवै पराक्रमस्य सर्वस्य सर्वोत्तमगुणस्य च सकलायादयायाश्च समाप्तिरिह भूपते राज्ञ आनन्दमारभ्य ब्रह्मलोकान्तभूमिषु आनन्दाये स्थिताः सर्वे तेऽत्रैवान्तर्भवन्ति इति ते वर्णितं राजन्मणिद्वीपं महत्तरं महादेव्याः परं स्थानं सर्वलोकोत्तमोत्तमम् एतस्य स्मरणात् सद्यः सर्वं पापं विनश्यति प्राणोत्क्रमणसन्धौ तु स्मृत्वा तत्रैव गच्छति अध्यायपञ्चकं त्वेतत् पठेन्नित्यं समाहितः भूतप्रेतपिशाचादिबाधा तत्र भवेन्न हि नवीनगृहनिर्माणे वास्तुयागे तथैव च पठितव्यं प्रयत्नेन कल्याणं तेन जायते इति श्रीदेवी भागवते महापुराणे अष्टादशास्यां संहितायां 12 स्कन्धे 12 हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीमद्देवी भागवतान्तर्गतमणिद्वीपवर्णन फलश्रुति अथ 13 पुराणफलप्रदर्शनं। व्यास उवाच इति ते कथितं भूप यद्युत्पृष्टं त्वया नघ नारायणेन यत्प्रोक्तं नारदाय महात्मने श्रुत्वैतत्तु महादेव्याः पुराणं परमाद्भुतं कृतकृत्यो भवेन्मथ्यो देव्याः प्रियतमो हि सः कुरु चाम्बामखं राजन् स्वपितृद्धरणाय वै खिन्नोऽसि येन राजेन्द्र पितुर्ज्ञात्वा तु दुर्गतिं गृहाणत्वं महादेव्या मन्त्रं सर्वोत्तमोत्तमं यथा विधिविधानेन जन्मसाफल्यदायकम् सूत उवाच तच्छ्रुत्वा नृपसाद्धूलः प्रार्थयित्वा मुनीश्वरं तस्मादेव महामन्त्रं देवी प्रणवसंज्ञकं दीक्षाविधिं विधानेन जग्राह नृपसत्तमः तत आहूय धौम्यादीन्नवरात्रसमागमे अम्बायज्ञं चकाराशु वित्तसाठ्यविवर्जितः ब्राह्मणैः पाठयामास पुराणं त्वेतदुत्तमम् श्रीदेव्यग्रेऽम्बिका प्रीत्यै देवी भागवतं परं ब्राह्मणान् भोजयामासाभ्यसङ्ख्यातान् सुवासिनीः कुमारीर्वटुकादींश्च दीनानाथांस्तथैव च
द्रव्यप्रदानैस्तान् सर्वान् सन्तोष्य वसुधाधिपः समाप्य यज्ञं संस्थाने संस्थितो यावदेव हि तावदेव हि चाकाशान्नारदः समवातरत् रणयन्महतीं वीणां ज्वलदग्निशिखोपमः ससम्भ्रमः समुत्थाय दृष्ट्वा तं नारदं मुनिम् आसनाद्युपचारैश्च पूजयामास भूमिपः कृत्वा तु कुशलप्रश्नं प्रपच्चागमकारणं राजोवाच कुत आगमनं साधो ब्रूहि किं करवाणि ते सनाथोऽहं कृतार्थोऽहं त्वदागमनकारणात् इति राज्ञो वचः श्रुत्वा प्रोवाच मुनिसत्तमः अध्याश्चर्यं मया द्रष्टं देवलोके नृपोत्तम तन्निवेदयितुं प्राप्तस्त्वत्सकाशे सुविस्मितः ते पिता दुर्गतिं प्राप्तो निजकर्मविपर्ययात् स एवायं दिव्यरूप वपुर्भूत्वाधुनैव हि देवदेवैस्तुतः सम्यगप्सरोभिः समं ततः विमानवरमारुह्य मणिद्वीपं गतोऽभवत् देवी भागवतस्यास्य श्रवणोत्थफलेन च अम्बामखफलेनापि पिता ते सुगतिं गतः धन्योऽसि कृतकृत्योऽसि जीवितं सफलं तव नरकादुद्धृतस्तात स्त्वया तु कुलभूषण देवलोके स्फीतकीर्तिस्तवाद्य विपुलाभवत् सूत उवाच नारदोक्तं समाकर्ण्य प्रेमगद्गदितां तरः पपातपादाम्बुजयोर्व्यासस्याद्भुतकर्मणः तवानुग्रहतो देवकृतार्थोऽहं महामुने किं मया प्रतिकर्तव्यं नमस्काराद्रुते तव अनुग्राह्यः सदैवाहमेवमेव त्वया मुने इति राज्ञो वचः श्रुत्वाप्यासीर्भिरभिनन्द्य च उवाच वचनं श्लक्ष्णं भगवान् बादरायणः राजन् सर्वं परित्यज्य भज देवी पदाम्बुजं देवी भागवतं चैव पठ नित्यं समाहितः अम्बामखं सदा भक्त्या कुरु नित्यमतं धृतः अनायासेन तेन त्वं मोक्ष्यसे भवबन्धनात् सन्तन्यानि पुराणानि हरिरुद्रमुखानि च देवी भागवतस्यास्य कलां नार्हन्ति षोडशीं सारमेतत्पुराणानां वेदानां चैव सर्वशः मूलप्रकृतिरेवैषा यत्र तु प्रतिपाद्यते समं तेन पुराणं स्यात् कथमन्यन्नृपोत्तम पाठे वेदसमं पुण्यं यस्य स्याज्जनमे जय पठितव्यं प्रयत्नेन तदेव विबुधोत्तमैः इत्युक्त्वा नृपवर्यं तं जगाम मुनिराट्ततः जग्मुश्चैव यथास्थानं धौम्यादिमुनयो मलाः देवी भागवतस्यैव प्रशंसां चक्रुरुत्तमां राजा सशास धरणीं ततः सन्तुष्टमानसः देवी भागवतं चैव पठन् शृण्वन् निरन्तरम् इति श्रीदेवी भागवते महापुराणे अष्टादशासाहस्र्यां संहितायां द्वादशस्कन्धे त्रयोदशोऽध्यायः। अथ चतुर्दशोऽध्यायः। देवी भागवतमहिमा। सूत उवाच अर्धश्लोकात्मकं यत्तु देवी वक्त्राब्जनिर्गतं श्रीमद्भागवतं नाम वेदसिद्धान्तबोधकम् उपदिष्टं विष्णवे यद्वटपत्रनिवासिने
शतकोटिप्रविस्तीर्णं तत्कृतं ब्रह्मणा पुरा तत्सारमेकतः कृत्वा व्यासेन शुकहेतवे 18 तु 12 स्कन्धसंयुतम् देवी भागवतं नाम पुराणं क्रथितं पुरा अद्यापि देवलोके तद्बहुविस्तीर्णमस्ति नानेन सदृशं पुण्यं पवित्रं पापनाशनम् पदे पदेष्वमेधस्य फलमाप्नोति मानवः पौराणिकं पूजयित्वा वस्त्राद्याभरणादिभिः व्यासबुद्ध्या तन्मुखात्तु श्रुत्वैतत्समुपोषितः लिखित्वा निजहस्तेन लेखकेनाथवा मुने प्रौष्ठपद्यां पौर्णमास्यां हेमसिंहासमन्वितम् दद्यौत्पौराणिकायाथ दक्षिणां च पयस्विनीं सालङ्कृतां सवत्सां च कपिलां हेममालिनीं भोजयेद्ब्राह्मणानन्तेऽप्यध्याय परिसम्मितान् सुवासिनीस्तावतीश्च कुमारीर्वटुकैः सह देवी बुद्ध्या पूजयेत्तान् वसनाभरणादिभिः पायसान्नवरेणापि गन्धस्रक्कुसुमादिभिः पुराणदानेनैतेन भूदानस्य फलं लभेत् इह लोके सुखी भूत्वाप्यन्ते देवी पुरं व्रजेत् नित्यं यः शृणुयाद्भक्त्या देवी भागवतं परं न तस्य दुर्लभं किञ्चित् कदाचित् क्वचिदस्ति अपुत्रो लभते पुत्रान् धनार्थी धनमाप्नुयात् विद्यार्थी प्राप्नुयात् विद्यां कीर्तिमण्डितभूतलः वन्द्या वा काकवन्द्या वा मृतवन्द्या च याङ्गना श्रवणादस्य तद्दोषान् निवर्तेत न संशयः यद्गेहे पुस्तकं चैतत्पूजितं यदि तिष्ठति तद्गेहं न त्यजेन्नित्यं रमा चैव सरस्वती नेक्षन्ते तत्र वेतालडाकिनी राक्षसादयः ज्वरितं तु नरं स्पृष्ट्वा पठेदेतत्समाहितः मण्डलान्नाशमाप्नोति ज्वरो दाहसमन्वितः शतावृत्त्यास्य पठनात् क्षयरोगो विनश्यति प्रतिसन्ध्यं पठेद्यस्तु सन्ध्यां कृत्वा समाहितः एकैकमस्य चाध्यायं स नरो ज्ञानवान् भवेत् शकुनांश्चैव वीक्षेत कार्याकार्येषु चैव हि तत्प्रकारः पुरस्तात्तु कथितोऽस्ति मया मुने नवरात्रे पठेन्नित्यं शारदीयेति भक्तितः तस्याम्बिका तु सन्तुष्टा ददातीच्छादिकं फलम् वैष्णवैश्चैव शैवैश्च रमो मा प्रीयते सदा सौरैश्च गाणपत्यैश्च स्वेष्टशक्त्यैश्च तुष्टये पठितव्यं प्रयत्नेन नवरात्रचतुष्टये वैदिकैर्निजगायत्री प्रीतये नित्यशो मुने पठितव्यं प्रयत्नेन विरोधो नात्र कस्यचित् उपासना तु सर्वेषां शक्तियुक्तास्ति सर्वदा तच्चक्तेरेव तोषार्थं पठितव्यं सदा द्विजैः स्त्रीशूद्रो न पठेदेतत् कदापि च विमोहितः शृणुयाद्विजवक्त्रात्तु नित्यमेवेति च स्थितिः किं पुनर्बहुनोक्तेन सारं वक्ष्यामि तत्त्वतः वेदसारमिदं पुण्यं पुराणं द्विजसत्तमाः वेदपाठसमं पाठे श्रवणे च तथैव हि सच्चिदानन्दरूपां तां गायत्री प्रतिपादितां नमामि ह्रीं मयीं देवीं धियो यो नः प्रचोदयात् इति सूतवचः श्रुत्वा नैमिषीयास्तपोधनाः पूजयामासुरत्युच्चैः सूतं पौराणिकोत्तमं
प्रसन्नहृदयाः सर्वे देवी पादाम्बुजार्चकाः निर्वृत्तिं परमां प्राप्ताः पुराणस्य प्रभावतः नमश्चक्रुः पुनः सूतं क्षमाप्य च मुहुर्मुहुः संसारवारिधेस्तातप्लवोऽस्माकं त्वमेव हि इति समुनिवराणामग्रतः श्रावयित्वा सकलनिगमगुह्यं पुराणं नतमथ मुनिसङ्घं वर्धयित्वा शिशाम्बाचरणकमलभृङ्गो निर्जगामाथ सूतः इति श्रीदेवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां द्वादशस्कन्धे चतुर्दशोऽध्यायः। द्वादशस्कन्धसमाप्तः।